श्रीगुरुभ्यो नमः। हरिः ओम्। श्लोकाध्ययनम् इत्याख्यायां मालिकायाम् अद्यतनश्लोकः एवं वर्तते। वागर्थाविव सम्पृक्तौ वागर्थप्रतिपत्तये जगतः पितरौ वन्दे पार्वती परमेश्वरौ। एतस्य श्लोकस्य पदच्छेदः एवं भवेत्। वाक् अर्थौ वागर्थौ समस्तं पदमस्ति, मध्ये जष्टसन्धिः अस्ति। वागर्थौ इव सम्पृक्तौ वागर्थप्रतिपत्तये वाक् अर्थप्रतिपत्तये जगतः पितरौ वन्दे पार्वती परमेश्वरौ। इदानीम् अन्वयं पश्यामः। वागर्थप्रतिपत्तये वागर्थौ इव सम्पृक्तौ जगतः पितरौ पार्वती परमेश्वरौ वन्दे। अत्र अयं भावः विद्यते। श्रीमतः कालिदासस्य श्लोकः वर्तते अयम्। अत्र कालिदासः जगतः पितरौ विश्वस्य मातापितरौ यौ पार्वतीपरमेश्वरौ उमामहेश्वरौ भवतः तौ अहं वन्दे इति मङ्गलश्लोकं रचयति। एवं वागर्थप्रतिपत्तये वाक् च अर्थः च वागर्थौ वागर्थयोः प्रतिपत्तये प्राप्त्यर्थं वागर्थसिद्धिः भवतु इति धिया वागर्थौ इव सम्पृक्तौ यथा वाक् वाणी पुनश्च तस्याः अर्थः कश्चन भवति, वाण्याः अर्थः भवति, तौ उभौ अपि अन्वितौ भवतः एव एकं त्यक्त्वा एकम् अतिरिच्य अन्यः न भवति। तथा भवतः वागर्थौ इव सम्पृक्तौ अन्वितौ जगतः पितरौ विश्वस्य माता च पिता च तौ विश्वस्य पितरौ पार्वतीपरमेश्वरौ उमामहेश्वरौ अहं वन्दे अहं प्रणमामि इत्ययं भावार्थः अत्र विद्यते। एषः श्लोकः अनुष्टुप् छन्दसि विद्यते। पुनः एकवारं श्लोकं गायामः। वागर्थाविव सम्पृक्तौ वागर्थप्रतिपत्तये जगतः पितरौ वन्दे पार्वती परमेश्वरौ। एतस्य श्लोकस्य अभ्यासं कुर्वन्तु। शुभमस्तु। धन्यवादः।